माध्यमिक शाला जूना देवळिया संस्कृत सप्ताह महोत्सव अस्माकं शालाया श्रावण मासे पूर्णिमा तिथियो सौराष्ट्र प्रदेश मोरबी जनपदस्य जूना देवळिया एक नामक ग्रामे संस्कृत सप्ताह महोत्सव अभवत्। तस्य सर्वेषां अभिमान प्रस्तुत। सर्वे छात्रा प्रथमं प्रार्थना वदन्ति। प्रार्थनाः प्रारम्भ करोतु।
संस्कृतशब्दस्य अर्थः पृच्छामि किं त्वम् उत्तरं ददसि आम् ततः पृच्छामि रामायणे कति काण्डाः सन्ति ते के सप्तकाण्डाः बालकाण्डाः वृश्चिकन्थकाण्डाः उत्तरकाण्डः अयोध्याकाण्डः सुन्दरकाण्डः अरण्यकाण्डः युद्धकाण्डः पञ्चमहाकाव्यानि तेषां रचयिता कः रघुवंशः कालिदासः कुमारसम्भवः कालिदासः विराटकुर्चिन्य भारविः शिशुपालं वधः माघः नैष्ठियचरित्रं श्रीहर्षः गद्यग्रन्थे कति प्रकाराः प्रकारद्वयं कथा आख्यायिका च इति वेदाः कति ते के चत्वारः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः प्रस्थानत्रय नाम किम् उपनिषदः भगवद्गीता ने ब्रह्मसूत्राणि संस्कृत शब्दस्य अर्थः पृच्छामि किं त्वम् उत्तरं ददासि आम् ततः पृच्छामि कालिदासस्य कृतयः कः नाटकानि अभिज्ञाशाकुन्तलं च विक्रमोर्वशीयं च मालविकाग्निमित्रं महाकाव्यद्वयं रघुवंशं च कुमारसम्भवं खण्डकाव्यद्वयं मेघदूतं च ऋतुसंहारं नवरसः वदतु शृङ्गारः वीरः करुणः अद्भुतः हास्यः भयानकः विभत्सः रोदः शान्तः प्रसिद्धाः दश उपनिषदः कथन्तु ईशः केन कठ प्रश्न माण्डुक्य तैत्तरीय एतरश्च छान्दोग्य बृहदारण्यक तथा त्रयगुणाः के सत्त्वगुण रजोगुण तमोगुण पाणिनिना विरचितस्य व्याकरणग्रन्थस्य नामाध्यायः अस्माकं देशः आर्यव्रतः अस्माकं देशः अस्ति आर्यव्रतः विश्वप्रसिद्धम् अस्ति भारत इंडिया इति आङ्ग्लभाषायां ख्यातिः अस्ति भारतवर्ष भारतीयसंस्कृतकेन्द्रम् अस्ति अयं देशः काश्मीरात् कन्याकुमारीपर्यन्तं पश्चात् बङ्गपर्यन्तं सुविस्तृतः वर्तते अयं देशे पूर्वदिशे बङ्गसागरेण पश्चिमदिशे अरबसागरेण दक्षिणदिशे हिन्दुमहासागरेण उत्तरदिशे हिमालयेन रक्षितः अयं देशे गङ्गा यमुना शत्रुज चन्द्रभागा कावेरी नर्मदा गोदावरी इत्यादिभिः नदीसमृद्धिः अस्ति भारतस्य पञ्चविंशति राज्यानि सन्ति भारतस्य राजधानी दिल्लीनगरी अस्ति अस्य देशस्य आदामान निकोबार चण्डीगढ दादरा नगर हवेली दमण दीव दक्षद्वीप पोण्डिचेरी अत्यन्ते केन्द्रशासिता प्रदेशाः सन्ति अस्माकं राष्ट्रियतन्त्र सार्वभौम प्रजासत्ताकम् अस्ति अस्य देशस्य जनाः विविधाः भाषाः भाषन्ते अस्य देशस्य जनाः विविधान् धर्मान् अनुसरन्ति अस्य देशस्य जनाः चित्रविचरणानि वस्त्राणि धारयन्ति अस्य देशस्य जनाः कस्य अपि राज्ये गन्तुं स्वतन्त्रः अस्ति अस्य देशस्य जनाः वाणिस्वातन्त्र्य व्यक्तिस्वातन्त्र्य धर्मस्वातन्त्र्य आजीविकस्वातन्त्र्य च अनुसरन्ति अस्य देशस्य जनाः साम्प्रदायिके सद्भावेन श्रद्धावन्तः सन्ति भारतेन 1947 स्वमे स्वातन्त्र्यं प्राप्तयं स्वयमेव प्रक्षेपणास्त्राणि विनिर्मितानि सन्ति भारतेन अवकाशे भास्कर आर्यभट्ट सेक्टर 1 सेक्टर 2 USLV इति आदयः कृत्रिम उपग्रहाः पोषिताः सन्ति भारतेन कामपुत्रः क्षेत्रे प्रगतिः कृता भारतेन अर्जुन शतध्वनि निर्माण कृतम् अस्मिन् देशे स्थाने स्थाने पावनानि तीर्थानि वर्तते भारतेन कृषि मुख्य व्यवसायः वर्तते भारतेन आध्यात्मिक ज्ञान भाण्डारज्ञानः वर्तते अस्मिन् देशे स्थाने स्थाने नद्यः प्रवहन्ति भारते 64 कोटिमिता मानवाः वसन्ति जयन्तु भारतं जयन्तु मे जन्मभूमे अहं त्वां संस्कृतशब्दस्य अर्थः
પૂછામિ કિમ ત્વમ જાનાસि શાટિકા આમ લેખની ચમસઃ વ્યંજનમ અગ્રજા પિતામહ દાદા અનુજઃ માતામહી નહીં